वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला पक्षतः सर्वेषां सर्वासां च कृते स्वागतं व्याहरामि। अहं प्रोफेसर किशोरचंद्र पाढ़ी। विषयः भवति लघुशब्देन्दु शेखरस्य संज्ञा प्रकरणम्। इदं प्रथमं पत्रं पाठ्यांशस्य नाम न वेत्ति विभाषा इति सूत्रं स्वं रूपं शब्दस्य अशब्दसंज्ञा इति सूत्रं च। अधुना सूत्रद्वयम् आधृत्य चर्चा करिष्यते। पाठ्यांशस्य मुख्याः अंशाः भवन्ति। न वेत्ति विभाषा सूत्रस्य अर्थनिर्णयः, विभाषा पदार्थः, उदाहरणं च। प्राप्त विभाषासु न वेत्ति सूत्रस्य प्रयोजनं, न वेत्ति सूत्रस्य प्रत्याख्यानं, स्वं रूपं सूत्रस्य संज्ञासूत्रत्वम्, अर्थवत् परिभाषायाः मूलं, स्वं रूपं सूत्रस्य प्रत्याख्यानम्। अधुना न वेत्ति विभाषा इति सूत्रस्य व्याख्यानम् उपस्थाप्यते। आदौ उपक्रमः। व्याकरणशास्त्रे बहूनि कार्याणि विकल्पेन विधीयन्ते। ऋषीणां मतभेदात् लोकव्यवहारात् च उभयविधानां प्रयोगाणां साधुत्वविधानाय पाणिनिना प्रयासः कृतः। यथा लोपः साकल्यस्य इति साकल्य ऋषेः मतेन लोपो भवति, अन्येषां मतेन लोपो न भवति। एवंच भाषायाम् इति शब्दः लोकव्यवहारस्यापि निर्देशः कृतः। एकस्मिन् समये निषेधमुखेन विधिमुखेन च एकस्य सूत्रस्य प्रवृत्तिर्न संभवति। एतदर्थं पाणिनिना न वेत्ति विभाषा इति सूत्रं विरचितम्। अनेन सूत्रेण निषेध विकल्पयोः विभाषा संज्ञा विहिता। पाणिनिना विकल्पेन विधानाय स्वकीये शास्त्रे वा बहुलम् अन्यतरस्याम् उभयथा इत्यादयः शब्दाः व्यवहृताः। स्वशास्त्रे विभाषा संज्ञा सत्त्वेपि लोकविज्ञानार्थ अर्थलाघव दृष्ट्या च एताः संज्ञाः प्राचीन आचार्येभ्यः उद्धृताः। वस्तुतः वा विभाषा अन्यतरस्याम् एतेषां शब्दानाम् अर्थविषये सूक्ष्मभेदो वर्तते। एतद्विषये अग्रे आलोचयिष्यते। अधुना सूत्रार्थः उपस्थाप्यते। न वेत्ति विभाषा इति संज्ञासूत्रम् इदम्। न इति अव्ययपदम्, वा इति अव्ययपदम्, इति अव्ययपदम्, विभाषा प्रथमान्तं पदम्। न च वाच इति द्वन्द्वसमासः। न वेत्ति समुदायस्य निपातान्तत्वेन अव्ययत्वात् विभक्तेः लुक् भवति। द्वन्द्वान्ते श्रूयमाणं पदं प्रत्येकम् अभिसंबध्यते इति न्यायेन इति शब्दस्य प्रत्येकम् अन्वयः नेति वेति द्वयं विभाषा संज्ञकं भवति। निषेध विकल्पयोः विभाषा संज्ञा स्यात्
इति सूत्रार्थः। अधुना सूत्रस्य प्रयोजनम् उपस्थाप्यते। नवा शब्दो निषेधवाची एकनिपातोऽपि अस्ति, यथा भवता ग्रामो गन्तव्यो नवा इति, परन्तु शु अत्र न गृह्यते। निषेधमात्रस्य विभाषा संज्ञा स्वीकारे विभाषा दीक्षमासे इति सूत्रात् निषेधार्थक विभाषा ग्रहण अनुवृत्त्या सिद्धे न बहुव्रीहौ इत्यत्र न ग्रहणं व्यर्थं स्यात्। सर्वत्र विभाषापद घटितेषु सूत्रेषु निषेध एव अर्थः न स्वीकर्तुं शक्यते। मेध्यः पशु अनडवान् विभाषितः इति वेदे केवल विकल्पोपि विभाषा शब्दार्थः। वेदे निषेधार्थे विकल्प शब्दस्य प्रयोग न भवति। पाणिनि व्याकरणे मिलितयोः निषेध विकल्पयोः विभाषा संज्ञार्थं न वेत्ति विभाषा इति सूत्रं पाणिनिना प्रणीतम्। अत्र इति शब्दस्य अर्थबोधः कथं भवति, अत्र विषये विचारः क्रियते। लोके शब्दाः अर्थबोधकाः एव। यथा गामानय इत्यादौ गोशब्देन अर्थो बुध्यते। अर्थबोधनार्थं शब्द प्रयोगः क्रियते। लोके घट इति उच्चारिते घट शब्द प्रकारक घट विशेष्यक उपस्थिति भवति। शास्त्रे तु घटाद्यर्थ प्रकारक शब्द विशेष्यक उपस्थिति जायते। अतएव अग्नेर्ढक् इति सूत्रेण अग्निशब्दात् ढक् प्रत्ययो भवति, न तु अग्न्यर्थात् ढक् प्रत्यय। दाहजनकात् अग्नि रूप अर्थात् ढक् कर्तुं न शक्यते। इति शब्दस्य कार्यं विविच्यते। इति शब्दः प्रकारता विशिष्यतयोः विपर्यासं करोति, किन्तु पदपदार्थयोः विपर्यासं न विदधाति। अतः लोके इति शब्द व्यवहारे अर्थ प्रकारिका शास्त्रे शब्द प्रकारिका उपस्थितिः जायते। गामानय इत्यत्र अर्थ विशेष्यक बोध भवति, अतः गो व्यक्तेः आनयनं भवति। किन्तु गो इति अयम् आह इत्यत्र इति शब्द समव्यवहारात् गो शब्द विशेष्यक बोधो जायते। गो शब्द विशेष्यक अर्थ प्रकारक उपस्थितिः अत्र जाता। क्वचित् तत्पदार्थ विपर्यासकः इति शब्दः, यथा अनुवादवाक्ये इति शब्देन अर्थस्य विपर्यासो न भवति, यथा इति हेतुः तद्भवे इति काव्य प्रकाशे लिखितम् अस्ति। अत्र अर्थ विपर्यासः न भवति। इति शब्दः व्यर्थः। स्वरूपम् इति सूत्रस्य प्रत्याख्याने न वेत्ति विभाषा इति सूत्रे इति शब्दो व्यर्थः। भाष्यकारेण स्वरूपम् शब्दस्य अशब्द संज्ञा इति सूत्रं प्रत्याख्यातम्। अतः यत्रार्थे कार्यं न संभवति तत्र शब्दः गृह्यते। अतः अत्र सूत्रे
इति शब्दस्य किमपि प्रयोजनं नास्ति। यथा अग्नेर्ढकित्यादौ दाहवाचकात् अग्नेः ढक् प्रत्ययस्य कर्तुम् अशक्यतया तद्वाचक अग्निशब्दः गृह्यते। अत्र सूत्रे तु अर्थे कार्यस्य बाधो नास्ति। तथा च निषेधविकल्पयोः विभाषा संज्ञा सिद्ध्यति इति शब्दं विनापि, अतः सूत्रे इति शब्दः व्यर्थः। सूत्रे संज्ञे निरूपणं क्रियते। व्याकरणशास्त्रे स्वं रूपं शब्दस्य शब्दसंज्ञा इति सूत्रबलात् सूत्रस्थाः संज्ञाभिन्नाः शब्दाः स्वरूपबोधकाः भवन्ति। यथा दाधा गोदाभ सूत्रे दाधा शब्दौ दाधा बोधकौ स्तः, तथैव न वेत्ति विभाषा सूत्रे न वा शब्दयोः स्थाने न वा शब्दौ आदेशौ स्याताम् इति अर्थः स्यात्। परन्तु अत्र सूत्रे इति शब्दग्रहणात् अर्थस्य प्राधान्यं स्वीकृतं, न तु शब्दस्य प्राधान्यं। तथा च न वा शब्दयोः अर्थौ निषेधविकल्पौ विभाषा संज्ञौ स्तः, अतः निषेधविकल्पौ संज्ञिनौ भवतः। यत्र विभाषापदम् उच्चारितं तत्र निषेधस्य विकल्पकस्य च संज्ञाज्ञानं भवति। अधुना विभाषायाः भेदः उपस्थाप्यते। व्याकरणशास्त्रे त्रिविधा विभाषा स्वीकृता, यथा प्राप्त विभाषा, अप्राप्त विभाषा, प्राप्त प्राप्त विभाषा च। यत्र नित्ये कार्ये प्राप्ते पुनः विकल्पेन विधीयते सा प्राप्त विभाषा। यथा दिवस तदर्थस्य इति सूत्रम्। अत्र सूत्रेण नित्यतया षष्ठी प्राप्नोति, तत्र विभाषा उपसर्गे इति विकल्पेन षष्ठी विधीयते। अथवा द्वन्द्वे च इति नित्यतया सवर्ण संज्ञा निषेधे प्राप्ते विभाषा जसि सूत्रेण विकल्पेन भवति। यथा वर्णाश्रमेतरे वर्णाश्रमेतराः इति प्रयोगः भवति। अतः प्राप्त विभाषा इयम्। यत्र केनापि अप्राप्ते कार्ये विकल्पेन विधीयते तत्र अप्राप्त विभाषा। यथा जरया जरस अन्यतरस्याम् इति सूत्रम्। अत्र जरसादेशः केनापि सूत्रेण न प्राप्तः। जरसादेशः अनेन सूत्रेण विकल्पेन विधीयते, अतः अप्राप्त विभाषा इयम्। तृतीयं भवति प्राप्त प्राप्त विभाषा। यत्र उभयत्र विभाषा इति अस्माभिः उच्यते। यत्र अन्येन कार्ये प्राप्ते अप्राप्ते च उभयत्र विकल्पेन विधीयते तत्र प्राप्त प्राप्त विभाषा। यथा विभाषा स्वेह इति पाणिनि सूत्रं वर्तते। अत्र किति लिटि शुशुवतुः इत्यत्र वचि श्वपि यजादीनां किति इति सूत्रेण नित्ये संप्रसारणे प्राप्ते पिति लिटि सुषाव इत्यत्र अप्राप्ते संप्रसारणं विधीयते। अतः प्राप्त प्राप्त विभाषा इयम्
उभयत्र विभाषायम् इत्यपि उच्यते। प्राप्त विभाषा पक्षे अस्य सूत्रस्य किमपि प्रयोजनं नास्ति। अप्राप्त विभाषा पक्षेपि अस्य सूत्रस्य प्रयोजनं नास्ति। भावः अभावश्च इति द्वयं विकल्पार्थः। तथा च नित्ये प्राप्ते यत्र विकल्पेन तस्य विधानं भवति तत्र भावस्य सिद्धतया अभावमुखेन विभाषापदस्य प्रवृत्तिर्भवति। एवंच यत्र नित्ये अप्राप्ते विकल्पेन तस्य विधानं भवति तत्र अभावस्य सिद्धतया भावमुखेन विभाषापदस्य प्रवृत्तिर्भवति। एवं प्राप्त विभाषापक्षे भावस्य अर्थात कार्यस्य सिद्धतया अभाव एव विधेयः स्यात्। अतः निषेधमुखेन प्रवृत्ति भवति। तेन विभाषापदेन रूपद्वयं सिद्ध्यति। एतदर्थं न वेत्ति विभाषा इति सूत्रं नावश्यकम्। अप्राप्त विभाषा पक्षेपि अभावस्य अर्थात कार्यस्य असिद्धतया भाव एव विधेयः स्यात्। अतः विधिमुखेन प्रवृत्ति भवति। तेन विभाषापदेन रूपद्वयं सिद्ध्यति। एतदर्थं न वेत्ति विभाषा इति सूत्रं नावश्यकम्। प्राप्त विभाषा स्थले न वेत्ति सूत्रस्य प्रयोजनम् अस्ति। तद अधुना विचार्यते। एकेन पदेन एकस्मिन् समये एकरूपेण उपस्थितिः कर्तुं शक्यते, किन्तु भिन्नरूपेण भावमुखेन अभावमुखेन च उपस्थितिर्न भवति। अप्राप्ते अभावानुवादकपूर्वकं भावस्य एव विधेयता इष्यते। प्राप्ते तु भावानुवादपूर्वकम् अभावस्य एव विधेयता इष्यते। एकेन वाक्येन भावाभावयोः उभयोः विधानं न संभवति। तेन सूत्राणां प्रवृत्तिर्न स्यात्। अतः उभयमुखेन प्रवृत्त्यर्थं निषेधविकल्पयोः विभाषा संज्ञा पाणिनिना विहिता। सूत्रे कृते तु विभाषापदघटितसूत्रेषु न वेत्ति सूत्रेण पूर्वं न इति उपतिष्ठते। तथा च सूत्रस्य प्राप्तौ विधेः निषेधो भवति। ततः प्राप्तिस्थले अप्राप्तिस्थले च उभयत्र विधेयस्य अप्राप्तत्वेन समीकृते लक्ष्ये एकरूपेण एव वा शब्दस्य अर्थस्य विकल्पस्य उपस्थितिः स्यात्। एवंच पक्षे भावः पक्षे अभावः सिद्धः। श्रुतक्रमानुरोधात् आदौ निषेधः ततः विकल्पेन प्रवृत्तिः। एवं रूपेण प्राप्त विभाषा स्थले न वेत्ति सूत्रस्य प्रयोजनम् अस्ति इति शास्त्रकारैः प्रदर्शितम्। उभयत्र विभाषायाः उदाहरणं भवति विभाषास्वेः इति सूत्रम्। विभाषास्वेः इति सूत्रेण श्वयतेः सम्प्रसारणं विकल्पेन विधीयते। स्वीधातोः किति लिटि सुषुवतुः इत्यस्य वचि श्वपि इत्यनेन नित्यं सम्प्रसारणं प्राप्नोति। सुषाव इत्यत्र पिति लिटि सम्प्रसारणं न प्राप्नोति। अतः विभाषास्वेः इत्यनेन विकल्पेन सम्प्रसारणं विधीयते। इदं प्राप्त विभाषा इत्युच्यते। सकृतुच्चरितः शब्दः
शक्रुत एव अर्थं गमयति इति न्यायेन विभाषापदात् एकमुखेन उपस्थितिः स्यात् अभावमुखेन बोधे शुशाव इत्यत्र संप्रसारणं न स्यात् यतः संप्रसारणस्य स्वतः भावात् तस्य विधानं न संभवति। अभावमुखेन उपस्थितौ शुशुवतुः इत्यत्र विकल्पेन संप्रसारणं न स्यात् क्वचित् विधिमुखेन क्वचित् निषेधमुखेन उभयथा प्रवृत्तिर्न संभवति। तत्र विधेय भेदात् वाक्य भेद दोषः स्यात्। अतः प्राप्त प्राप्त विभाषार्थं न वेत्ति विभाषा इति सूत्रम् आवश्यकम्। अधुना अन्यतरस्यां पदघटितेषु सूत्रेषु कथं कार्यनिर्वाह स्यात् इति शंका आगच्छति। यदि उभयत्र विभाषास्थलेषु उभयमुखेन प्रवृत्तिः न संभवते तदर्थं न वेत्ति विभाषा इति सूत्रम् आवश्यकम्। तर्हि अन्यतरस्यां वा प्राचाम् इत्यादि पद घटितेषु अपि प्राप्त प्राप्त विधायक सूत्रेषु उभयमुखेन प्रवृत्ति न स्यात्। अतः कथं कार्यनिर्वाह स्यात् इति प्रश्नः समुदेति। यथा हृक्रोरन्यतरस्याम् इति सूत्रं वर्तते। अभि अवपूर्वक हृधातोः भक्षणार्थत्वात् गति बुद्धि प्रत्यवसानार्थ शब्द कर्म अकर्मकाणाम अणिकर्ता सणौ इति सूत्रेण कर्म संज्ञा प्राप्नोति। एवंच हृक्रोरन्यतरस्याम् इति सूत्रेण विकल्पेन कर्म संज्ञा विधीयते। अतः प्राप्त विभाषा इयम्। अतः हारयति कटं भृत्यम् इत्यत्र कर्म संज्ञा केनापि सूत्रेण न प्राप्नोति। अत्र अप्राप्तायां कर्म संज्ञायां हृक्रोरन्यतरस्यां सूत्रेण विकल्पेन कर्म संज्ञा विधीयते। अतः अप्राप्त विभाषा इयम्। उभयत्र विभाषा इयम् इत्यपि उच्यते। यथा उभयत्र विभाषास्थले वैरूप्यात् वाक्य भेदात् च उभयमुखेन प्रवृत्तिर्न भवति तथैव अन्यतरस्यां पदघटित सूत्रेषु उभयमुखेन प्रवृत्ति न स्यात् इति प्रश्नः समुदेति। अत्र समाधानम् उपस्थाप्यते। वस्तुतः उपायान्तराभावात् उभयमुखेन प्रवृत्तिः करणीया गौरवञ्च सोढव्यम्। एवमेव विभाषापद घटितेषु सूत्रेषु अपि वाक्यभेदम् उपकल्प्य उभयमुखेन सूत्रस्य उपस्थितिः करणीया। एवंच न वेत्ति विभाषा इति सूत्रं नावश्यकम्। भाष्यकृतापि लक्ष्यानुरोधात् उभयमुखेन प्रवृत्तिर्वाच्या इति उक्त्वा समाहितम्। विभाषापद घटिते सूत्रेपि तथैव अस्तु। एवंच सूत्रं न करणीयम् इति पतंजलिना महाभाष्ये उक्तम्। तथा च जातिपक्ष व्यक्तिपक्षयोः उभयोरपि पक्षयोः प्रत्याख्यानं भाष्ये कृतम्। अधुना इति शब्दस्य विभाषापदेन सम्बन्धः स्यातिति शंका आगच्छति। काकाखि गोलोक न्यायेन इति शब्दस्य विभाषापदेपि सम्बन्धः स्वीकरणीयः। तेन विभाषापदार्थवाचकाः सर्वे शब्दाः संज्ञाः स्युः। तथा च अन्यतरस्याम् इति पदबोध्यस्य अभाव समानाधिकरण
इत्यादि अर्थस्य विभाषा पदार्थतया तस्यापि संज्ञात्वं स्यात् तथा च उभय विधार्थबोधकत्वेन न कोऽपि दोषः इति शङ्कते। अधुना समाधानं क्रियते। वस्तुतः अर्थः संज्ञा क्वचिदपि नोपलभ्यते। अर्थाक्षिप्त शब्दमात्रं संज्ञा इत्यपि न युक्तम्। एकस्य अर्थस्य निषेध विकल्पात्मकस्य समान फलक अनेक संज्ञाकरणस्य प्रत्याख्यानं भाष्ये विहितम्। वृद्धिरादैच सूत्रे भाष्ये अनाकृतिः संज्ञा इत्युक्तम्। न आकृतिः जातिः यस्याः सा अनाकृतिः संज्ञा। अनाकृतिः नाम अभिन्ना एका इत्यर्थ। एकस्य अनेक संज्ञाकरणे गौरवम् अपि स्यात्। लघ्वर्थं हि संज्ञाकरणम् इति भाष्यकारेण उक्तम्। इत्थं न वेत्ति विभाषा इति सूत्रं व्याख्यातम्। अधुना सूत्रस्य सारः उपस्थाप्यते। न वेत्ति विभाषा इति संज्ञा सूत्रं निषेध विकल्पयोः विभाषा संज्ञा भवति। न च वाच इति द्वन्द्व समासः लोके शब्द प्रकारक अर्थ विशेष्यक बोधो भवति। इति शब्देन अर्थ प्रकारक शब्द विशेष्यक बोधो भवति। इति शब्दः प्रकारता विशेष्यतयोः विपर्यासं करोति। इति शब्द व्यवहारे लोके अर्थ प्रकारिका शास्त्रे शब्द प्रकारिका उपस्थिति भवति। अनुवाद वाक्ये इति शब्दः न पदार्थ विपर्यासकः। संरूपम् इति सूत्रस्य प्रत्याख्याने इति शब्दो व्यर्थः। विभाषा त्रिविधा भवति। प्राप्त विभाषा, अप्राप्त विभाषा, प्राप्त प्राप्त विभाषा। प्राप्त विभाषा स्थले अप्राप्त विभाषा स्थले च न वेत्ति सूत्रस्य आवश्यकता नास्ति। प्राप्त प्राप्त विभाषा स्थले अर्थात उभयत्र विभाषा पक्षे सूत्रम् आवश्यकम्। भावः अभावश्च इति द्वयं विकल्पार्थः। विधिमुखेन निषेधमुखेन च प्रवृतौ सूत्रमिदं कृतम्। अन्यतरस्यां पदघटिते सूत्रेपि उभयमुखेन प्रवृत्ति न संभवति। लक्ष्यानुरोधात् उभयमुखेन प्रवृत्तिः करणीया। न वेत्ति विभाषा इति सूत्रं पतञ्जलिना प्रत्याख्यातम्। अधुना यत् द्वितीयं सूत्रं स्वरूपं शब्दस्य अशब्द संज्ञा इति तस्य व्याख्यानम् उपस्थाप्यते। आदौ उपक्रमः। लोके शास्त्रे च यस्य कस्यापि शब्दस्य उच्चारणे शब्दस्य स्वरूपं तस्यार्थश्च प्रतीयते। लोके शब्दे कार्यं न संभवति। अतः अर्थस्य प्राधान्यं शब्दस्य अप्राधान्यं वर्तते। यदि शास्त्रे अर्थस्य प्राधान्यं स्वीकरिष्यते तर्हि सर्वं शास्त्रीय कार्यं व्यर्थं भविष्यति। यथा राजससुरात् यत् इत्यादौ राजादिपदात् उपस्थितस्य मांसपिण्डात्मक राजपदार्थस्य उत्पद्यमानेन यत्प्रत्ययेन सह पौर्वापर्यं न सिद्ध्यति। एवं च अग्नेढक् इत्यत्र अग्निरूपार्थात् परो ढक् न संभवति। तथा च अनुवृत्तं प्रातिपदिकपदं शब्दात्मकम्। अतः राजससुरात् अग्निप्रभृतीनाम् अर्थपरत्वम्। अतः शब्दस्य अर्थेन सह अभेदान्वयो न संभवति। अतः सूत्रं व्यर्थं स्यात्। तथा च सूत्रारंभ सामर्थ्यात् बहुलक्ष्य संस्कारानुरोधेन च सूत्रोपात्त शब्दात् एव परः प्रत्ययो
जथा शब्दतो नियमार्थतया न किंतु नियमो अर्थतः फलितः। अधुना सूत्रार्थः उपस्थाप्यते। अत्र सूत्रे चत्वारि पदानि सन्ति। शब्दे शब्दशास्त्रे संज्ञा शब्दसंज्ञा, सप्तमी तत्पुरुषः, न शब्दसंज्ञा अशब्दसंज्ञा न तत्पुरुषः, स्वं प्रथमान्तं पदं रूपं प्रथमान्तं शब्दस्य षष्ट्यन्तं अशब्दसंज्ञा प्रथमान्तं। शब्दस्य स्वं रूपं संज्ञे शब्दशास्त्रे या संज्ञा तां विना इति सूत्रार्थ। अत्र स्वशब्द आत्मीयवाची अर्थात स्वशब्दः अर्थस्य वाचकः, रूपशब्दः शब्दस्वरूपस्य बोधकः। अधुना स्वं रूपम् इति सूत्रस्य संज्ञासूत्रत्वं प्रतिपाद्यते। स्वं रूपम् इति सूत्रस्य संज्ञासूत्रत्वं न संभवति इति शंका भवति। यतः वृद्धिरादैच् इत्यादौ यथा संज्ञा संज्ञिनोः समान विभक्तित्वेन निर्देशः कृतः तथैव अत्र सूत्रे नास्ति। तत्र समान विभक्तित्वं न दृश्यते। अतएव शंका आगच्छति, स्वं रूपं शब्दस्य शब्दसंज्ञा इति किं विधं सूत्रम् अस्ति। वस्तुतः इदं संज्ञासूत्रम् अत्र बोध्यम् इति पदम् अध्याह्रियते। तथा च उभयोः समान विभक्तित्वम् उपपन्नम्। रूप्यते बोध्यते अनेन इति रूपम् शब्दस्य स्वम् अर्थः, रूपं शब्दस्वरूपं च संज्ञे, तयोः शब्दार्थयोः मध्ये अर्थः न विशेष्यः। अर्थः शब्दस्य विशेषणं किन्तु शब्दस्य आनुपूर्वी रूपस्य प्राधान्यं। बोधकत्वात् शब्दः संज्ञा संरूपं संज्ञे बोध्यत्वात्। इत्थम् अस्य संज्ञासूत्रत्वं सिद्धम्। अर्थवत् परिभाषायाः सूत्ररूपत्व प्रतिपादनं क्रियते। अधुना सूत्रे स्वशब्द रूपशब्दयोः ग्रहणात् अर्थविशिष्टः शब्दः संज्ञे शब्दशास्त्रीय संज्ञां विना इति सूत्रार्थः फलितः। अनेन अर्थवाचक शब्दस्य एव ग्रहणं सिद्ध्यति। अतः अनर्थक शब्दस्य ग्रहणं व्यावर्तते। तस्मात् अर्थग्रहणेनानर्थक्यस्य इति एषा परिभाषा सिद्धा भवति। अर्थवत् परिभाषा विशिष्ट रूप उपपादने एव प्रवर्तते इति उपस्थाप्यते। अर्थवत् परिभाषा वर्णग्रहणेन प्रवर्तते। एतत्तु लस्य सूत्रभाष्ये स्पष्टम्। यं च परिभाषा विशिष्ट रूप उपपादन स्थले एव प्रवर्तते। आनुपूर्वी रूप विशिष्ट रूप उपपादने एव अर्थस्य विशेषणतया शब्दस्य विशेष्यतया उपस्थितिः संभवति। विशिष्ट रूप उपपादने एव अर्थस्य विशेषणतया शब्दस्य च विशेष्यतया उपस्थितिः संभवति। विशिष्ट रूप उपपादनम् एव अर्थवत् परिभाषायाः मूलं भवति। अर्थवाचक पदातेव विशिष्य अर्थस्य उपस्थितिः भवति, न तु वर्णमात्रस्य। अतः वर्णग्रहणे अर्थवत् परिभाषा नोपतिष्ठते। गौणमुख्य न्यायः एतत् मूलकः इति विविच्यते।
अर्थः द्विविधः लौकिकः शास्त्रीयश्च अन्वय व्यतिरेकाभ्यां प्रकृति प्रत्ययादि बोध्यः शास्त्रीयोऽपि अर्थः कल्पितः। पुनरपि अर्थः द्विविधः मुख्यः गौणश्च। एवं प्रकारेण शास्त्रे द्विविधः अर्थः गृहीतः। एतन्मूलकः गौणमुख्ययोः मुख्यकार्यसम्प्रत्ययः इति परिभाषा स्वीक्रियते। गौणमुख्ययोः अर्थयोः मुख्ये एव अर्थे कार्यप्रवृत्तिर्भवति न तु गौणे अर्थे इति परिभाषार्थ। अभिधया प्रतीयमानो अर्थः मुख्यः लक्षणया प्रतीयमानः गौणः। अभिव्यक्ति पदार्था इति श्लोकस्य मूलं गौणमुख्य न्यायः एव इति विचार्यते। अभिव्यक्ति पदार्था ये स्वतंत्राः लोकविश्रुताः शास्त्रार्थः तेषु कर्तव्यः शब्देषु न तदुक्तिषु इति कारिका वर्तते। अस्य श्लोकस्य मूलं गौणमुख्य न्यायः एव। यथा गौणमुख्य न्यायः पदकार्य विषयकः तथैव अयं श्लोकोऽपि। ये शब्दाः स्वतन्त्राः लोक व्यवहारादीनां प्रसिद्धिं प्राप्ता अतः अभिव्यक्ति पदार्थाः प्रसिद्धाः सन्ति। मुख्यार्थ शब्देषु सूत्राणां प्रवृत्तिः कर्तव्या। मुख्यार्थात् अन्येषु सूत्र प्रवृत्तिरूपः न कर्तव्यः इति न्यायस्य विषयः। अशब्द संज्ञायाम् इति पदोपादानं व्यर्थम् इति शंका। दाधाघुदापिति सूत्रे स्वरूप रूपेण घुसंज्ञापदम् अनुपूर्विबोधकम्। अतः दाधा धातुः घुसंज्ञा विधानं व्यर्थम्। अतः घुसंज्ञा विधान सामर्थ्यात् दाधारूपयोः बोधे अशब्द संज्ञायाम् इति पदस्य उपादानं व्यर्थम् इति शंका गच्छति। अधुना अस्याः शंकायाः समाधानम् उपस्थाप्यते। हि झल्यगुः इति सूत्रेण आकारस्य इत्वं विधीयते, किन्तु घुसंज्ञकस्य धातुः न भवति। यदि अत्र घुसंज्ञ स्वरूपं गृह्यते तदा घु इत्यस्य अकारत्वाभावात् इत्वे न प्राप्नोति। अतः अघोः इति निषेधः व्यर्थः स्यात्। अतः घुस्वरूपं न गृह्णाति। तथा च अत्र घुपदेन धातोः ग्रहणाय सूत्रं चरितार्थम्। एवं च उपसर्गे घुः किः इत्यत्र घुपदात् स्वरूपम् इति सूत्रेण घुधातोः ग्रहणं स्यात्। तद्वारणाय धातोः च ग्रहणाय सूत्रे अशब्द संज्ञायाम् इति उक्तम्। सूत्रे अशब्द संज्ञा इत्यत्र समास निर्णयः विधीयते। अधुना अत्र शब्दस्य संज्ञा शब्द संज्ञा इति षष्ठी तत्पुरुषो समास न स्यात्। षष्ठी तत्पुरुष समासे विवक्षिते गुण वृद्धि घु घ इत्यादिषु शब्दस्य संज्ञासु स्वरूपम् इति सूत्रस्य प्रवृत्त्या अदेङ्गादेः अर्थस्य संज्ञिनः ग्रहणं भवति। एवं च कर्तृरीप्सिततमं कर्म इत्यादिना विहिता कर्म संज्ञा विक्लित्यादि फलाश्रयस्य स्वरूपम् इति सूत्रं प्रवर्तते। तथा च कर्मणि अण इति सूत्रे कर्मपदे
कर्मपद स्वरूपस्य ग्रहणं स्यात् एवं च कुंभकारः इत्यादि प्रयोगः न सिद्ध्यति। अतः षष्ठी तत्पुरुष समासः न करणीयः। अत्र शब्दपदं लक्षणया शब्दशास्त्र परम शब्दशास्त्रे संज्ञा शब्दसंज्ञा इति सप्तमी तत्पुरुष समासः न शब्दसंज्ञा अशब्दसंज्ञा इति नय समास तथा च शब्दे शब्दशास्त्रे व्याकरणे या संज्ञा सा स्वरूपम न गृह्णाति किंतु संगिनमेव गृह्णाति इति अर्थः। अधुना स्वरूपम इति सूत्रस्य प्रत्याख्यान प्रकारः उपस्थाप्यते। भाष्ये स्वरूपम इति सूत्रम प्रत्याख्यातम् उपलब्धः एव शब्दो अर्थं बोधयति। क्वचित् शास्त्रीय कार्ये अर्थस्य अयोग्यत्वात् उपात शब्दो ग्रहीष्यते। अतः अग्नेढक इत्यत्र उच्चारितात् अग्निशब्दात् ढक् प्रत्ययो भवति न तु वह्नि शब्दात्। शब्दशास्त्रीयेषु घु घ इत्यादि संज्ञादिषु स्वं रूप ग्रहणवारणाय अपि अस्य सूत्रस्य प्रयोजनं नास्ति। तथा च भाष्ये आचार्य प्रवृत्तिः यत् शब्द संज्ञायां न स्वरूप विधिर्भवतीति षड्भ्यो लुक् इत्यादौ सर्वत्र सस्पदेन स्वरूप ग्रहणे ससिति पूर्व्यः ग्रहणं संभवति। अतः षट्संज्ञा सूत्रे शान्तत्वेन सस् इत्यस्य षट्संज्ञा विधानं व्यर्थं स्यात्। षट्संज्ञां विनापि स्वरूप ग्रहणात् षड्भे लुक् इत्यस्य प्रवृत्ति स्यात्। अतः षट्संज्ञा विधानं व्यर्थीभूय ज्ञापयति यत् अत्र व्याकरण शास्त्रे शब्द शास्त्रीय संज्ञा शब्दाः स्वरूपस्य ग्राहकाः न भवन्ति। अतः सूत्रे अशब्द संज्ञायाम् इत्यपि नावश्यकम्। सूत्रं विना कार्यसिद्धि प्रकारः उपस्थाप्यते। शब्दस्य स्वरूपे अर्थे च खण्डशः शक्ति स्वीक्रियते। एवं भूतः कश्चन प्रत्ययः ज्ञानं न भवति यत्र शब्दो न भाषते। तदुक्तं भर्तृहरिणा न सोऽस्ति प्रत्ययलोके यः शब्दानुगमादृते यत्र कार्ये अर्थस्य बाधः तत्र शब्दस्य प्राधान्यम्। अर्थस्य शब्दे विशेषणं यत्र तु अर्थे कार्यस्य बाधो न भवति तत्र अर्थे एव विशिष्यः। अर्थस्य विशिष्यतया यत्र अन्वयः न संभवति तत्र सर्वथा अर्थस्य परित्यागे मानाभावात् सति संभवे विशेषणतया अन्वयः स्वीकरणीयः। तेन अर्थवाचकः शब्दः गृहीतः इति अर्थवत् ग्रहण परिभाषा अपि सिद्धा भवति। स्वं रूपं सूत्रसत्त्वे लक्ष्य सिद्धिः इति विविच्यते। अर्थे कार्यस्य अबाधात् जनपद अपत्य पशु देवतादि स्थलेषु अर्थो न शब्दे विशेषणम्। सर्वत्र लक्ष्यानुसारी व्याख्या कर्तव्या। स्वं रूपं सूत्रं न स्वीकरणीयम्। विभाषा वृक्ष मृगः इत्यादि सूत्रे वृक्ष विशेषणानां प्लक्ष न्यग्रोधादीनां ग्रहणं भवति परन्तु वृक्ष इति शब्द स्वरूपस्य ग्रहणं न भवति। स्वेपूषः इत्यत्र स्वशब्देन स्व इत्याकारकं स्वरूपं स्वपोषं तत्पर्यायः धनपोषं तद्विशेष्यं गोपोषं गृह्यन्ते। अनेन सूत्रेण णमुल् प्रत्ययो विहितः। पक्षी मत्स्य मृगान् हन्ति इत्यत्र मत्स्यपदेन मीनरूपार्थस्य विशेषाणां स्वरूपस्य च ग्रहणं भवति। स्वरूपे मत्स्यिकः पर्याये मैनिकः विशेषे शाकुनिकः इत्यादयः प्रयोगाः
सिद्ध्यन्ति। इत्थं तत्र स्वं रूपं शब्दस्य अशब्दसंज्ञा इति सूत्रं न करणीयं, करणे तु गौरवं भवति। परन्तु स्वं रूपम् इति सूत्रारम्भे तु केवलं स्वरूपस्य एव ग्रहणं स्यात्, अन्यार्थः यत्नविशेषः कर्तव्यः स्यात्। स्वं रूपम् इति सूत्रस्य अभावे तु लक्ष्यानुसारी व्याख्यानात् एव सर्वम् इष्टं सिद्ध्यति। अतः यत्नविशेषो न कर्तव्यो भवति। ज्ञापकसिद्धं न सार्वत्रिकम् इति विविच्यते। शब्दशास्त्रीय संज्ञाशब्दाः स्वरूपस्य ग्राहका न भवन्ति इति भाष्ये ज्ञापितम्। यदि एवं स्यात् तर्हि नदी पौर्णमासी अग्राह्यणीभ्यः इत्यत्र नदीपदेन नदीसंज्ञायाः ग्रहणं स्यात्। एवं च नदीपदेन स्वरूपग्रहणं न सिद्ध्यति इति शंका न करणीया। यतः ज्ञापकसिद्धस्य असार्वत्रिकत्वम् आचार्यैः प्रतिपादितम्। अत्र ज्ञापितार्थम् अनादृत्य दोषस्य परिहारो विधेयः। एवं अस्य सूत्रस्य व्याख्यानं समाप्तम्। अधुना पाठ्यस्य सारः उपस्थाप्यते। स्वं रूपं शब्दस्य शब्दसंज्ञा इति संज्ञासूत्रम्। स्वं रूपम् इति सूत्रं नियमार्थम्। स्वशब्दः अर्थस्य वाचकः, रूपशब्दः शब्दस्वरूपस्य बोधकः। शब्दस्य स्वं रूपं च संज्ञे, अर्थः शब्दस्य विशेषणम्, आनुपूर्वी रूपस्य शब्दस्य प्राधान्यम्। शब्दशास्त्रीय संज्ञां विना अर्थविशिष्ट संज्ञा इति सूत्रार्थः। अतः अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम् इति परिभाषा सिद्धा। वर्णग्रहणे अर्थवत् परिभाषा न प्रवर्तते, विशिष्ट रूप उपादाने एव प्रवर्तते। गौणमुख्य न्यायोपि एतन्मूलकः एव। शब्दे शब्दशास्त्रे व्याकरणे संज्ञा शब्दसंज्ञा सप्तमी तत्पुरुषः। न शब्दसंज्ञा अशब्दसंज्ञा इति नये तत्पुरुषः। स्वं रूपम् इति सूत्रं भाष्यकृता प्रत्याख्यातम्। लक्ष्यानुसारी व्याख्यानात् एव कार्यं करणीयम्। स्वं रूपम् इति सूत्रारम्भे गौरवं स्यात्, यत्नविशेषः करणीयश्च इति व्याख्यानं समाप्तम्।